जय देवी जगद्धात्री त्रिपुराद्ये त्रिदेवते भक्तेभ्य वरदे देवी महिषघ्नि नमोऽस्तु ते। घोर विघ्न विनाशाय कुलाचार समृद्धये नमामि वरदे देवी मुण्डमाला विभूषणे। रक्तधारा समाकीर्णे करकाञ्ची विभूषिते सर्वविघ्नहरे काली नमस्ते भैरवप्रिये। नमस्ते दक्षिणामूर्ते काली त्रिपुरभैरवी भिन्नाञ्जनचयप्रख्ये प्रवीणशवसंस्थिते गलत्सनितधाराभिः स्मेराननसरोरुहे पीनोन्नतकूचद्वन्द्वे नमस्ते घोरदक्षिणे। आरक्तमुखसन्ताभिर्नेत्रालिभिर्विराजिते शवद्वयकृतोत्वंशे नमस्ते मदविह्वले। पञ्चासनमुण्डघटितमाला लोहितलोहिते नानामणिविशोभाढ्ये नमस्ते ब्रह्मसविते। शवास्थीकृतकेयूर शङ्खकङ्कणमण्डिते शववक्षसमारूढे नमस्ते विष्णुपूजिते। शवमांसकृतग्रासे षट्प्रहासैर्मुहुर्मुहुः मुखशीघ्र स्मितामोदे नमस्ते शिववन्दिते। खड्गमुण्डधरे वामे सर्पे भयवरप्रदे दन्तुरे च महारौद्रे नमस्ते चण्डनायिके। त्वं गतिः परमा देवी त्वं माता परमेश्वरी त्राहि मां करुणाशारदे नमस्ते चण्डनायिके। नमस्ते कालिके देवी नमस्ते भक्तवत्सले मूर्खतां हर मे देवी प्रतिभा जयदायिनी गद्य पद्यमयीं वाणीं तर्क व्याकरणादिकम् अनधीतगतं विद्यां देहि दक्षिणकालिके। जयं देहि सभामध्ये धनं देहि धनागमे देहि मे चिरजीवित्वं कालिके रक्ष दक्षिणे। राज्यं देहि यशो देहि पुत्रां दारं धनं तथा देहान्ते देहि मे मुक्तिं जगन्मातः प्रसीद मे। ॐ मङ्गला भैरवी दुर्गा कालिका त्रिदशेश्वरी उमा हैमवती कन्या कल्याणी भैरवेश्वरी काली ब्राह्मी च माहेशी कौमारी वैष्णवी तथा वाराही बाशली चण्डी त्वां जगर्मनय सदा। उग्रतारेति तारेति शिवत्ते गजटेति च लोकोत्तरेति कालीति यते कृतिभिः सदा। यथा काली तथा तारा तथा छिन्ना च कुल्लुका एकमूर्तिश्चतुर्भेद देवी त्वं कालिका पुरा। एकद्वित्रिविधा देवी कोटिधानन्तरूपिणी अङ्गङ्गिङ्कुरिनामभेदै कालिकेति प्रगीयते। शम्भु पञ्चमुखेनैव गुणान् वक्तुं न ते क्षमः चापलैर्यत्कृतं स्तोत्रं क्षमस्व वरदा भव। प्राणान् रक्ष यशो रक्ष पुत्रान् दानं धनं तथा सर्वकाले सर्वदेशे पाहि मां दक्षिणकालिके। यः संपूज्य पठित स्तोत्रं दिवावरात्रिसन्धयो धनधान्यं तथा पुत्रं लभते नात्र संशयः। इति महाकालविरचितं श्रीमद् दक्षिणकालिका स्तोत्रं समाप्तम्। ॐ कृशधरी महाचण्डी मुक्तकेशी बलिप्रिये कुलाचार प्रसन्यास्ये नमस्ते शङ्करप्रिये। घोरदंष्ट्रे कोटराक्षी कीटी शब्दप्रसादिनी घूर घोर रवास्फारे नमस्ते चित्तवासिनी। बन्धूका पुष्पसङ्काशे त्रिपुरे भयनाशिनी भाग्योदय समुत्पन्ने नमस्ते वरवन्दिनी। जय देवी जगद्धात्री त्रिपुराद्ये त्रिदेवते भक्तेभ्य वरदे देवी। महिषग्नि नमोऽस्तु ते। घोर विघ्न विनाशाय कुलाचार समृद्धये नमामि वरदे देवी मुण्डमाला विभूषणे। रक्तधारा समाकीर्णे करकाञ्ची विभूषिते सर्वविघ्नहरे काली नमस्ते भैरवप्रिये। नमस्ते दक्षिणामूर्ते काली त्रिपुरभैरवी भिन्नाञ्जनचयप्रख्ये प्रवीणशवसंस्थिते गलत्सनितधाराभिः स्मेराननसरोरुहे पीनोन्नतकूचद्वन्द्वे नमस्ते घोरदक्षिणे। आरक्तमुखसन्ताभिः नेत्रालीभिर्विराजिते शवद्वयकृतोत्वंशे नमस्ते मदविह्वले। पञ्चासनमुण्डघटितमाला लोहितलोहिते नानामणिविशोभाढ्ये नमस्ते ब्रह्मसविते। शवास्थीकृतकेयूर शङ्खकङ्कणमण्डिते शववक्षसमारूढे नमस्ते विष्णुपूजिते। शवमांसकृतग्रासे षट्प्रहासैर्मुहुर्मुहुः मुखशीघ्र स्मितामोदे नमस्ते शिववन्दिते। खड्गमुण्डधरे वामे सर्पे भयवरप्रदे दन्तुरे च महारौद्रे नमस्ते चण्डनायिके। त्वं गतिः परमा देवी त्वं माता परमेश्वरी त्राहि मां करुणाशारदे नमस्ते चण्डनायिके। नमस्ते कालिके देवी नमस्ते भक्तवत्सले। मूर्खतां हर मे देवी प्रतिभा जयदायिनी गद्य पद्यमयीं वाणीं तर्क व्याकरणादिकम् अनधीतगतं विद्यां देहि दक्षिणकालिके। जयं देहि सभामध्ये धनं देहि धनागमे देहि मे चिरजीवित्वं कालिके रक्ष दक्षिणे। राज्यं देहि यशो देहि पुत्रां दारं धनं तथा देहान्ते देहि मे मुक्तिं जगन्मातः प्रसीद मे। ॐ मङ्गला भैरवी दुर्गा कालिका त्रिदशेश्वरी उमा हैमवती कन्या कल्याणी भैरवेश्वरी काली ब्राह्मी च माहेशी कौमारी वैष्णवी तथा वाराही बाशली चण्डी त्वां जगर्मनय सदा। उग्रतारेति तारेति शिवत्वेकजटेति च लोकोत्तरेति कालीति ज्ञते कृतिभिः सदा। यथा काली तथा तारा तथा छिन्ना च कुल्लुका एकमूर्तिश्चतुर्भेद देवी त्वं कालिका पुरा। एकद्वित्रिविधा देवी कोटिधानन्तरूपिणी अङ्गङ्गिङ्कुरिनामभेदै कालिकेति प्रगीयते। शम्भु पञ्चमुखेनैव गुणान् वक्तुं न ते क्षमः। चापलैर्यत्कृतं स्तोत्रं क्षमस्व वरदा भव। प्राणान् रक्ष यशो रक्ष पुत्रान् दानं धनं तथा सर्वकाले सर्वदेशे पाहि मां दक्षिणकालिके। यः संपूज्य पठित स्तोत्रं दिवावरात्रिसन्ध्ययो धनधान्यं तथा पुत्रं लभते नात्र संशयः। इति महाकालविरचितं श्रीमद् दक्षिणकालिका स्तोत्रं समाप्तम्।